ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ॐ ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः
स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ॐ ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ॐ ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं
शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ॐ ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्।
ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ॐ ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ॐ ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा।
ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ॐ ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ॐ ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा।
ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम् ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम् ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम् ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम् ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम् ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम् ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम् ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम् ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम् ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम् ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम् ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम् ॐ ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम् ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम् ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम् ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम् ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम् ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम् ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्
ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ॐ ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ॐ ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्।
ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ॐ ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्। ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं श्मशानवासिन्यै नमः स्वाहा। ॐ
ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम् ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम् ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम् ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम् ॐ ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम् ऐं ह्रीं श्रीं क्लीं कालिके क्लीं श्रीं ह्रीं ऐं शमशानवासिन्यै नमः स्वाहा। ॐ नमश्चण्डिकायै यद्गुह्यं परं लोके सर्वरक्षाकरं नृणाम्